सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समागम्य दृष्टुमप्यगतो रणम् उपागम्याद्ब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वान् विमर्श समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं रश्मिवन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय सर्वदेवात्मको ह्येष तेजस्विरश्मिभावनः एष देवासुरगणान् लोकान् भादिकमस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रोदनदः कालो यमः सोमो ह्यपाम्पतिः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय पितरो वसवः साध्य अश्विनौ मरुतो मनुः वायुर्भग्निप्रजा प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्य खगभूषा कपस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेतो दिवाकरः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय हरिदश्व सहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भशिशिरः तपनो भास्करो रविः अग्निगर्भोदिथे पुत्र शङ्खशिशिरनाशनः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय व्योमनाथस्तमो भेदे ऋग्यतु सामभारकः घनवृष्टिरपमित्रः पिङ्गलिभिक्तलङ्गमः आदपि मण्डली मृत्यु पिङ्गल सर्वभवोद्भवः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय रक्तग्रहताराणाम् अतिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः
नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय ब्रह्मेशानाच्युतेशाय सूर्य आदित्यवर्चसे भास्वते सर्वपक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय तप्तशामीकराभाय पत्नये विश्वकर्मणे नमस्तमोभिघ्नाय ऋजये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः मायत्येष तपत्येष वर्षत्येष कपस्तिभिः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय येषु सुप्तेषु जागर्ति भूतेषु परिष्ठितः एष एवाग्निहोत्रं च बलं शैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय ये नमापत्सु कृत्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीतति राघव पूजयस्वैनमेकाग्र देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो नारायणाय अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यति त्वं मुक्त्वा तदागस्त्यो जगामशयदागतम् एतच्छ्रुत्वा महातेज नष्टशोको भवत् तथा तारयामास सुप्रीतः राघव प्रयतात्मवान् सूर्यनारायणाय नमो सूर्यनारायणाय सूर्यनारायणाय नमो सूर्यनारायणाय आदित्यं प्रेक्षधत्वा तु परं हर्षमवाप्तवान् त्रिनाशम्य सुशीर्भूत्वा तनुराधार्य वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता तदेतस्य ध्रुपवति सूर्यनारायणाय नमो सूर्यनारायणाय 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 अतरवितरवतन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानब्रह्ममयं सुरेशममलं लोकैकचिन्तस्त्वयम् इन्द्रादित्यनरादिपं सुरगुरुं त्रैलोक्यचूडामणिं ब्रह्मा विष्णु शिवस्वरूपहृदयं वन्दे सदा भास्करं भानुमास्करमार्तण्डं छण्डरश्मे दिवाकरः
आयुरारोग्यमैश्वर्यं श्रियं पुत्रां च देहि मे।